सर्वाबाधा विनिर्मुक्तो धनधान्य सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। अद्य पुनः अहं समुपस्थितोऽस्मि वैयाकरणसिद्धान्तकौमुद्याः अध्यापनार्थं। यद्यपि बहु समयः सञ्जातः, मध्ये विलम्बः आगतः, तत्र उच्यते एव श्रेयांसि बहुविघ्नानि। अतः यदि किमपि श्रेयस्करं कार्यं भवति तत्र विघ्नाः तु भवन्त्येव। अतः तत्र विघ्नाः सन्ति तथापि कार्यं भवति, विघ्नाः तु मध्ये मध्ये आगच्छन्ति। अतः पुनः चलिष्यति। अस्य समूहस्य संस्थापकानां परमपूज्यानां संस्कृतेः शास्त्राणां प्रचारकाणां परमपूज्यानां प्रोफेसर मदन मोहन झा गुरुकल्पानां चरणकमलयोः प्रणतिं विनिवेदयामि। यतोहि ते परम औदाराः सन्ति, परम छात्रहितकारकाः सन्ति। तेषां सर्वदैव चिन्तनं भवति छात्राणां हितं कथं स्यात्, छात्राणां कथं वर्धनं स्यात्, छात्राणां शास्त्रज्ञानं कथं स्यात् इति सर्वदैव ते चिन्तयन्ति। तादृशानां परमपूज्यानां पुनः धन्यवादं व्याहरामि। एवमत्र समुपस्थिताः ये सन्ति, ये च पश्यन्ति अनन्तरमपि तेषां समेषां स्वागतं। नमो नमः। अद्य अहं पुनः समुपस्थितोऽस्मि। तत्र अध्यापनार्थं किञ्चित् विलम्बः सञ्जातः वर्तते, तथापि तत्र विघ्नवशात् वैयाकरणसिद्धान्तविषयं प्रति गच्छामः। तत्र वैयाकरणसिद्धान्तकौमुद्याः पाठः प्रचलति। तत्र मङ्गलाचरणं सञ्जातं वर्तते। अधुना अग्रे विचारः क्रियते। तत्र अथ संज्ञाप्रकरणम् इति वर्तते। अथ संज्ञाप्रकरणम् इति वर्तते। प्रारम्भतः प्रचलति, सर्वेपि जानन्ति। अत्र विद्वांसः सन्ति, सर्वेपि योग्याः सन्ति। तत्र वैयाकरण मङ्गलाचरणं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति रीत्या तत्र मङ्गलाचरणोपरि संक्षेपेण विचारः सञ्जातः वर्तते। अग्रे अथ संज्ञाप्रकरणमिति दीक्षितमहोदयस्य प्रतिज्ञावाक्यं वर्तते। अतः इतः एव ग्रन्थः आरभ्यते इति मन्यते। ग्रन्थस्य आरम्भः वर्तते, यतोहि मङ्गलाचरणं तु ग्रन्थादौ वर्तते। यदि आदिशब्दस्य अर्थः आद्यवयवः स्वीक्रियते तर्हि ग्रन्थस्य आद्यवयवः वर्तते, तर्हि ग्रन्थघटिकीभूतः एव वर्तते। अतः तत्र अथ संज्ञाप्रकरणम् इति प्रतिज्ञावाक्यं वर्तते दीक्षितमहोदयस्य। तत्र अथ इति शब्दः प्रयुक्तः वर्तते। एवञ्च संज्ञाप्रकरणमिति। तत्र अथ शब्दस्य को अर्थः? अथ शब्दस्य अर्थः कः? तर्हि अथ शब्दः भावार्थकः, प्रारंभार्थकः, मंगलार्थकः, अधिकारार्थकः, नानार्थकः। अथ शब्दस्य नाना अर्थः दृश्यते, लक्षितो भवति। तर्हि अथ शब्दानुशासनमित्यत्र अथ शब्दस्य अधिकारार्थः, अथित्यं शब्दः अधिकारार्थः प्रयुज्यते। अतः अथ शब्दस्य अर्थः अधिकारोपि भवति, अधिकारार्थकः अथ शब्दः वर्तते। एवमेव
ओंकारश्चाथ शब्दस्य द्वावेतौ ब्रह्मणा पुरा इत्यादिना तस्मान् मांगलिकौ भौ इति रीत्या तत्र मंगलार्थकः अपि यत् शब्दः वर्तते। अतः अथ शब्दस्य अत्र आरम्भार्थकः एवमेव अत्र अथ शब्दस्य अर्थः कः इति चेत् प्रसङ्गवशादेव तस्य नानार्थक शब्दस्य तात्पर्यवशादेव प्रकरणवशादेव नानार्थकस्य शब्दस्य अर्थः कः इति ज्ञातव्यः। यतोहि यथा हरिशब्दः नानार्थकः वर्तते किन्तु तत्र कुत्र कः अर्थः हरिपदेन बोधव्यः इति प्रकरणादेव ज्ञानं भवति। यथा सशङ्खचक्रो हरिः इत्यत्र हरिशब्दोक्ते किं ज्ञायते? सशङ्ख शङ्खचक्र समव्याहारात् किं ज्ञायते? हरिशब्दस्य अर्थः विष्णुरूपः अर्थः नारायणरूपार्थ प्रत्यायकः हरिशब्दः इति ज्ञायते शङ्खचक्र समव्याहारात्। अतः नानार्थकः यः भवति तदर्थस्य ज्ञानं तु प्रकरणादिना एव ज्ञानं सम्भवति। तस्मात् शङ्खचक्रो हरिः इत्यत्र हरिशब्देन नहि वानरूपार्थस्य बोधः भवति अपितु विष्णुरूपार्थस्यैव बोधः नारायणरूपार्थस्यैव बोधः भवति। तद्वदेव प्रकृतस्थलेपि प्रकरणादिना एव तात्पर्यवशादेव हरिशब्दस्य अर्थः कः इति अथ संज्ञा प्रकरणम् अथ संज्ञा प्रकरणम् इत्यत्र अथ शब्दस्य अर्थः कः इति प्रकरणादेव ज्ञातव्यः बोधव्यः। तर्हि अत्र अथ शब्दः प्रारम्भार्थकः वर्तते आरम्भार्थकः वर्तते। संज्ञा प्रकरणस्य अधुना आरम्भः क्रियते। संज्ञा प्रकरणम् इत्युक्ते संज्ञानां प्रकरणं संज्ञा प्रकरणम्। संज्ञाबोधक संज्ञापदेन किं गृह्यते? संज्ञाबोधक सूत्रं गृह्यते। संज्ञाबोधक सूत्राणां प्रकरणं संज्ञा प्रकरणं। संज्ञा इत्युक्ते संज्ञाबोधक सूत्रं संज्ञापदेन किं गृह्यते? संज्ञाबोधक सूत्रं गृह्यते। अतः संज्ञानां प्रकरणम् इत्युक्ते संज्ञाबोधक सूत्राणां प्रकरणं संज्ञा प्रकरणम्। अस्मिन् प्रकरणे कीदृशानि सूत्राणि भवन्ति इति चेत् कानि सूत्राणि भवन्ति इति चेत् संज्ञाबोधक यानि सूत्राणि संज्ञाबोधकानि यानि सूत्राणि सन्ति तान्येव अस्मिन् प्रकरणे भवन्ति। अतएव एतस्य प्रकरणस्य नाम संज्ञाप्रकरणं वर्तते। यतोहि अस्मिन् प्रकरणे अस्मिन् प्रकरणे संज्ञाबोधक सूत्राणामेव उल्लेखः वर्तते, सूत्राणामेव वर्णनं वर्तते, सूत्रोपरि एव विचारः वर्तते। तस्मात् अस्य प्रकरणस्य नाम संज्ञाप्रकरणं वर्तते। अतः संज्ञाप्रकरण इत्यत्र संज्ञापदेन किं गृह्यते? संज्ञाबोधक सूत्रं गृह्यते। अतः संज्ञाप्रकरणम् इत्यत्र प्रकरणपदस्य प्रक्रियन्ते विभाज्यन्ते नेति प्रकरणम्। येन किं भवति? विभाजनं भवति, विभागः भवति, तत् प्रकरणम् उच्यते। अतः संज्ञानां प्रकरणं संज्ञाप्रकरणम् इत्यधिया संज्ञाबोधक सूत्राणाम् अत्र विभागः वर्णनं विचारः सर्वं वर्तते। तस्मात् इदं संज्ञाप्रकरणम् इत्युच्यते। यतोहि भगवता पाणिनिना अष्टाध्यायी विरचिता। तत्र अष्टाध्याय्यां नानाविधानि सूत्राणि वर्तन्ते। संज्ञा अतएव उक्तं नानाविधानि इत्युक्ते षड्विध सूत्रं वर्तते। किं संज्ञा च परिभाषा अतएव उच्यते संज्ञा च परिभाषा च विधिर्नियम एव च अधिदेशोऽधिकारश्च षड्विधः सूत्रलक्षणम् इति एवं रीत्या षड्विध सूत्राणि सन्ति, षड्विधानि सूत्राणि वर्तन्ते। अतः किमस्ति तत्र संज्ञा अस्मिन् प्रकरणे कीदृशी संज्ञाबोधक सूत्राणामेव वर्णनं वर्तते, विचारः वर्तते। अतः इदं प्रकरणं संज्ञाप्रकरणम् इत्युच्यते। तत्र शक्तिग्राहकत्वं किं नाम संज्ञासूत्रत्वम् इति चेत् शक्तिग्राहकत्वं संज्ञासूत्रत्वम् इत्युच्यते। अतः तादृशं शक्तिग्राहकानि यानि सूत्राणि सन्ति तान्येव
संज्ञासूत्राणि इत्युच्यन्ते तान्येव च अस्मिन् प्रकरणे सन्ति। अतः अस्य प्रकरणस्य नाम संज्ञाप्रकरणमिति वर्तते। यथा वृद्धिरादैच् पश्यन्तु, वृद्धिरादैच् वृद्धिपदस्य कुत्र शक्तिः, कस्मिन् अर्थे शक्तिः? यतोहि शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्यात् व्यवहारतश्च वाक्यस्य शेषात् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति धिया व्याकरणं शक्तिग्राहकं वर्तते। शक्तिग्राहकेषु व्याकरणं वर्तते, अतः व्याकरणं शक्तिग्राहकं वर्तते। तस्मात् वृद्धिपदस्य कुत्र शक्तिः, कस्मिन् अर्थे शक्तिः इति चेत् वृद्धिरादैच् इदं सूत्रं शक्तिं ग्राहयति, बोधयति। यद् वृद्धिपदस्य आदैचार्थे शक्तिः, वृद्धिपदे आदैचार्थनिरूपिता शक्तिः तिष्ठति। यतोहि अर्थनिरूपिता शक्तिः शब्दे तिष्ठति, अर्थनिरूपिता शक्तिः शब्दे तिष्ठति। सर्वैः अपि ज्ञातव्यः, अर्थनिरूपिता शक्तिः शब्दे तिष्ठति। तस्मात् किमस्ति, वृद्ध्यर्थ आदैचार्थनिरूपिता शक्तिः कुत्र तिष्ठति, वृद्धिपदे वर्तते इति किं बोधयति, वृद्धिरादैच् इदं सूत्रं बोधयति। तस्मात् आदैचार्थनिरूपितशक्तिग्राहकत्वेन कथं शक्तिग्राहकत्वं संज्ञासूत्रत्वं कथम् एतल्लक्षणं गच्छति संज्ञासूत्रेषु इति वदामि, संघटनं करोमि। पश्यन्तु, शक्तिग्राहकत्वं संज्ञासूत्रत्वम् इति संज्ञासूत्रस्य लक्षणं वर्तते। तर्हि शक्ति किं वर्तते, वृद्धिर। यथा पश्यतु, वृद्धिरादैच् इदं किमस्ति, संज्ञासूत्रं वर्तते। कथं शक्तिं ग्राहयति, बोधयति इति वदामि। तत्र शक्तिः आदैचार्थनिरूपिता शक्तिः कुत्र वर्तते, वृद्धिपदे वर्तते। अतः आदैचार्थनिरूपिता शक्तिः वृद्धिपदे वर्तते, तादृशीमेव शक्तिं बोधयति। कः, किं, वृद्धिरादैच् इदं सूत्रम्। अतः वृद्धिरा आदैचार्थनिरूपिता या शक्तिः वर्तते, तादृशीं शक्तिं बोधयति, ज्ञापयति। किं, वृद्धिरादैच् इदं सूत्रं। तस्मात् शक्तिग्राहकत्वं कुत्र वर्तते, वृद्धिरादैच् इत्यस्मिन् सूत्रे वर्तते। तस्मात् भवति वृद्धिरादैच् इदं सूत्रं संज्ञासूत्रम्। एवमेव सर्वत्रैव लक्षणस्य संघटनं करणीयं। मुखनासिकावचनो नासिकः, तुल्यासप्रयत्नं सवर्णं हलन्त्यं, सर्वत्र संज्ञासूत्रेषु लक्षणम् इदं गच्छति। एवं रीत्या एव संघटनं करणीयम्। अतः संज्ञासूत्रत्वं किं नाम संज्ञासूत्रत्वम् इति चेत् शक्तिग्राहकत्वं संज्ञासूत्रत्वम्। इतोपि अग्रे सुस्पष्टम्, इतोपि अग्रे व्याख्या भविष्यति वृद्धिरादैच् इत्यादि वर्णप्रसङ्गे, ततोप्यधिकं वदिष्यामि। किन्तु अत्र सामान्यरूपेण तत्र ज्ञानं जातं, बोधः सञ्जातः वर्तते। यत् किं नाम संज्ञाप्रकरणम् इत्यत्र संज्ञापदमागतं, तत्र संज्ञापदेन किं गृह्यते, संज्ञासूत्रं गृह्यते। किं नाम संज्ञासूत्रं चेत् शक्तिग्राहकत्वं संज्ञासूत्रत्वं। कथं गच्छति वृद्धिरादैच् इत्यादि यथा संज्ञासूत्रं वर्तते, तत्र कथं गच्छति एतल्लक्षणम् इत्यपि संघटनं कृतम्। अतः संज्ञानां प्रकरणं संज्ञाप्रकरणमिति जातं। संज्ञाप्रकरणम् इत्युक्ते संज्ञासूत्राणां प्रकरणं, संज्ञाबोधकसूत्राणां प्रकरणं संज्ञासूत्रम्। तेषां प्रकरणं संज्ञाप्रकरणमिति गच्छति। पुनः अग्रे गच्छामः, तत्र बहु विचारः वर्तते। अग्रे अस्ति अतुल मिश्रा महाभागाः सन्ति। एते आनन्दिताः भवन्ति, महान्तः विद्वांसः अपि सन्ति, अपि च पण्डिताः अपि सन्ति। सर्वेपि भवन्तः विद्वांसः सन्ति, पण्डिताः सन्ति, योग्याः सन्ति। समेषां स्वागतं करोमि, स्वागतं व्याहरामि। पुनः किं भवति, अग्रे अस्ति ऐयुण् चतुर्थसूत्रं वर्तते, ऐयुण् ऋलिक् इत्यादि। पुनः कश्चित् पृच्छति, भो ऐयुण् ऋलिक् ए ओङ् ऐ औ छाय वर टुल्लण् यम गर्णं झभै गर्दस् जब गर्दस् खप चटत चटतौ कपय शशर हल इत्यादि किमस्ति, चतुर्थसूत्रं वर्तते। पुनः कश्चित् यदि पृच्छति, भो अरे व्याकरणं पठितुम् इच्छामि,
व्याकरण वर्णन प्रसंगे इदं किं करोति अयुण् इत्यादि किं कथम एतद् वर्णं किमर्थं वर्णनं करोति वर्णबोधकं किमर्थं यत् सूत्रं वर्तते वर्णबोधकं यत् सूत्रम् अयुण् इत्यादि या सूत्राणि सन्ति तेषां किमर्थं वर्णनं करोति भो। तो कोई कहे नहीं भाई नहीं, जैसे कहते हैं कि बनाने चले गणपति जी बना दिए क्या बानर, तो इस तरह से पढ़ाने क्या चले वैयाकरण, व्याकरण के तत्वों को वैयाकरण के सिद्धांतों को बताने चले, प्रतिज्ञा किए यम वैयाकरण सिद्धांत कौमुदी विरच्यते। तो वैयाकरण के जो तत्व हैं, व्याकरण जो पदार्थ है उसको आप क्या किए, व्याकरण पद बुद्धि जो अर्थ है उसका आप वर्णन करने चले और बना दिए क्या आयुण इत्यादि वर्ण बताने लगे सब। क्या यही व्याकरण है? का भैया यही तो सब कुछ है, यही है सब कुछ। एतद् मूलकमेव सर्वं वर्तते। ये सूत्र नहीं होते तो व्याकरण नहीं होता। अतः ये सूत्र मूलक ही व्याकरण, ये वर्ण मूलक जो माहेश्वर प्रोक्त वर्ण हैं, या आगे चर्चा होगी इनमें कि ये महेश्वर प्रोक्त हैं या कहीं वेद आदि में पढ़े हैं या कैसे ये इनका उद्भव हुआ, ये सब चर्चा होगी। तो ये अयुण इत्यादि क्या हैं, ये सब कहे, क्यों कहे भैया, किमर्थम वर्णोपदेश। तो इस विषय में वर्णों को उपदेश क्यों किया, इस विषय में भाष्यकार ने बृहद चर्चा की है। वृत्ति समवायार्थः वर्णानाम उपदेशः, अनुबंध करणार्थस्य वर्णानाम उपदेशः, इष्ट बुद्ध्यर्थस्य वर्णानाम उपदेशः इत्यादि रीत्या भाष्यकार ने बहुधा वर्णन किया है। तो हम लोग भी एक दो जान लेते हैं कि वृत्ति समवायार्थः वर्णानाम उपदेशः। पुनः जिज्ञासा होती को नाम वृत्ति समवायः कः इत्यस्यापि उपरि विचारः तत्र विग्रहः बहु प्रदर्शितः वर्तते। वृत्तये समवायः, वृत्तसमवायः, वृत्त्यर्थो समवायः, वृत्तिसमवायः इत्यादि नाना। तत्र का नाम वृत्तिः, वृत्तिसमवायः, वृत्तिसमवायार्थं वर्णानाम् उपदेशः। उपदेश पदस्य अर्थः आद्योच्चारणं वर्तते इति कथं ज्ञायते, अर्थात पूर्वक दिश धातु अर्थोच्चारणं वर्तते इति कथं ज्ञायते, तस्मादेव भाष्यात् ज्ञायते। अग्रे हलन्त्यम् इत्यस्य अर्थवर्णन प्रसंगे उपदेश पदार्थस्य विचारः भविष्यति। तत्र उपदेश पदस्य अर्थः कः वर्तते, उपदेश पदस्य अर्थः आद्योच्चारणमिति अस्ति। तत् कथम् उपदेश पूर्वक दिश धातु अर्थोच्चारणमिति भवति इति चेत् तत्र अस्मादेव भाष्यात् आगच्छति इति तत्र वदिष्यामि। एतत् भाष्यकारेण किमुक्तम्, उच्चारवर्णानाः उपदिष्टा इमे वर्णाः, उपदेशः उच्चारणमिति। तर्हि वदामि इति यस्मात् भाष्यकारेण उक्तम्, उच्चारवर्णानाः उपदिष्टा इमे वर्णाः, उपदेशः उच्चारणम्। अतः अस्मादेव भाष्यात् आगच्छति यद् पूर्वकदेश धातोः अर्थः किं वर्तते, उच्चारणमिति, आद्योच्चारणमिति भवति। अतः किमस्ति तत्र पुनः वदामि वृत्तिसमवायार्थं वर्णानाम् उपदेशः। तर्हि वृत्तिः किं वर्तते, वृत्तिः समवायः वर्तते, तदर्थं वर्णानाम् उपदेशः। तर्हि वृत्ति का वृत्तिः, तो शास्त्र प्रवृत्तिः वृत्तिः। का वृत्तिः, शास्त्र प्रवृत्तिः वृत्तिः। शास्त्र प्रवृत्तिः क्या है, वृत्ति। शास्त्र प्रवृत्तिः वृत्तिः। कः समवायः, वृत्ति समवायार्थः। तर्हि वृत्तिः तु शास्त्र प्रवृत्तिः संजाता वृत्तिः, पुनः समवायः कः इति चेत् तत्रैव भाष्ये लिखितं यत् वर्णानाम् आन्पूर्वेण क्रमेण सन्निवेशः समवायः। नहि समवायः इत्युक्ते समवाय सम्बन्धः ग्राह्यः। न्यायशास्त्रे प्रसिद्धः सम्बन्धः समवाय सम्बन्धः, सा अत्र समवाय ससम्बन्धः अत्र न गृह्यते समवायपदेन, अपि तु सम्बन्धः समवायः कः इति चेत् अतएव तस्य व्याख्यां करोति भाष्यकारः, अन्यथा तु तत् प्रसिद्धः एव वर्तते। बोधयति, नास्ति भो
अत्र समवायपदेन वृत्तिसमवायार्थः वर्णानाम् उपदेशः इत्यत्र समवायपदेन न हि समवायसम्बन्धः गृह्यते। न्यायशास्त्र प्रसिद्ध समवायसम्बन्धः न गृह्यते, अपितु समवायः कः इति चेत् वर्णानाम् आनपूर्वेण क्रमेण सन्निवेशः समवायः, अर्थात वर्णों का ये जो समवाय है, क्रमेण सन्निवेश आ ई उ ण रि रि इत्यादि जो क्या है, समवेश है, समवाय है, सन्निवेश है क्रमेण। इसी के लिए क्या किया, क्योंकि ये अन्यत्र उपलब्ध नहीं था, अन्यत्र सुकर आंजस्येन लब्ध नहीं था, इसीलिए क्या किया, इसको सर्ववेद्य नहीं था, इसीलिए इसको यहाँ क्या किया, क्रमेण सन्निवेश किया, और जिससे इसका क्रमेण ज्ञान हो जाए और फिर क्या हो जाए, शास्त्र की प्रवृत्ति हो जाए। क्योंकि अण आ ई उ अण, अब कहीं अण कहेंगे तो क्या होगा, जब ये क्रमेण क्रमेण पाठ है इनका, तभी ना अण कहने से आ ई उ इतने वर्णों का बोध हो गया। अब अण कहने से क्या होगा, कहीं भी अण ढलोपे पूर्व से दीर्घ होना इत्यादि में अण आएगा तो वहाँ अण से क्या लिया जाएगा, ये अण आ ई उ बोध हो जाता है। अतः सूत्रार्थ का तभी सूत्रार्थ हो सकता है, सूत्रों का वाक्यार्थ बोध तभी संभव है जब क्या करेंगे, ये वर्ण का क्रमेण सन्निवेश कर देंगे, तभी सूत्रों का अर्थ बोध होगा, तभी उनसे लक्ष्य की सिद्धि हो सकती है। अतः वर्णानां वृत्ति समवायार्थः वर्णानाम् उपदेशः, अनुबंध करणार्थस्य वर्णानाम् उपदेशः, अनुबंध करने के लिए वर्णों का उपदेश किया, अनुबंध द्वारा प्रत्याहार की सिद्धि के लिए वही लिखा भाष्यकार ने कि अनुबंध द्वारा अनुबंध किए तभी प्रत्याहार बनते हैं, प्रत्याहार सिद्धि होती है, तभी सत्य सूत्रों का अर्थबोध होता है। अतः अनुबंध करणार्थस्य वर्णानाम् उपदेशः, अतः अनुबंध करने के लिए वर्णों का उपदेश है। यहाँ एक और बात जानने लायक है, विचारणी है कि ये अयुण इत्यादि क्या है, सब वेद में पढ़े हुए, अतः ये श्रुति है, तो फिर इनको सूत्र पद से क्यों कहा जाता है। ये सभी लोग जानते हैं कि ये क्या है, सब वेद में पढ़े हुए हैं, अनपूर्वी ही क्या श्रुति है, अतः ये क्या है, वेद है, तो इसको सूत्र क्यों बोलते हैं आप। नहीं फिर गणानां त्वा गणपति गुंगा वामः इत्यादि जो मंत्र हैं उनको भी क्या बोलिए, श्रुति बोलिए, सूत्र बोलिए उनको भी। इसी को क्यों आप सूत्र बोलने लगे। चतुर्दश सूत्र बोलते हैं, लेकिन माहेश्वर सूत्र बोलते हैं, क्यों बोलते हैं। अक्षर समाम्नाय भी बोलते हैं, तो अक्षर समाम्नाय आम्नाय समाम्नाय शब्दयोर वेदे प्रसिद्धत्वात् कथम अत्र व्यवहारः इति चेत् अस्यापि वेदत्वात् किमुच्यते, आम्नाय समाम्नाय शब्दस्य प्रयोगः क्रियते। कि अयुण इत्यादि सूत्र क्या है, सब अक्षर समाम्नाय, अक्षर समाम्नाय आम्नाय समाम्नाय शब्द का प्रयोग कहाँ होता है, वेद में होता है। तो फिर अक्षर समाम्नाय इस सूत्र को क्यों करते हो, क्योंकि ये भी क्या है, वेद है। अतः ये वेद है तो इसको सूत्र पद से फिर क्यों कहते हैं आप, किं कारणम, अत्र कारणं किं वर्तते इति चेदुच्यते। भो महेश्वर प्रोक्त अनुबंध घटितत्वात् किं क्रियते, अस्य सूत्रत्वम्, अत्र सूत्रत्व व्यवहारः भवति, अस्य सूत्रत्व व्यवहारः भवति महेश्वर प्रोक्त अनुबंध घटितत्वेन। ये तो वेदे यत् पठितं वर्तते, वेदे या अनुपूर्वी वर्तते, तत्र अनुबंधाः न सन्ति, तत्र केवलम् आ ई उ इत्यादि अनुबंध रहिताः एव सन्ति। किन्तु अत्र किञ्चित् वैलक्षण्यं वर्तते, यत् किमस्ति, माहेश्वर प्रोक्त अनुबंध घटितत्वं वर्तते। अतः माहेश्वर प्रोक्त अनुबंध घटितत्वेन अत्र वेदतः अत्र किञ्चित् वैलक्षण्यं वर्तते, अतः अत्र सूत्रत्व व्यवहारः अत्र क्रियते। तस्मात् इदं सिद्धं जातं यत् किमस्ति, अयुण इत्यादि किमस्ति, वेदोऽपि वर्तते, अपि च अत्र सूत्रत्व व्यवहारः कथं भवति इति चेत् उक्तमेव। तर्हि वर्णानाम् उपदेशः किमर्थम्, अनुबन्धकरणार्थस्य वर्णानाम् उपदेशः। यदि अनुबन्धः क्रियते तदैव प्रत्याहारस्य सिद्धिः भवति, तदैव च अण् इत्यादि प्रत्याहाराणां बोधः भवति, तदैव पदार्थबोधः भवति, तदैव तत्तत्सूत्राणां बोधः भवति। अन्यथा तद्घटकं यत् पदमस्ति तदर्थस्य यदि बोधः न भविष्यति चेत् घटितबुद्धौ घटकज्ञानं कारणम् अथवा वाक्यार्थबोधे पदार्थज्ञानं कारणम् इति धिया तत्तत्सूत्राणाम् अर्थबोधः एव न भविष्यति।
अतः अनुबन्धकरणार्थस्य वर्णानाम् उपदेशः, इष्टबुद्ध्यर्थस्य वर्णानाम् उपदेशः, इष्टान वर्णान बोध्यामहे इति भाष्यकारः उक्ते। इष्ट वर्णों को हम लोग जानना चाहिए, समझना चाहिए। न च वर्णान अनुपदिश्य शक्याः विज्ञातुं, है कि नहीं? बिना वर्णों के उपदेश से इष्ट वर्ण कौन है वो हमको ज्ञान नहीं हो सकता है। अतः इष्ट वर्णों को जानने के लिए भी क्या किया? वर्णों का उपदेश किया, आयुण इत्यादि पढ़ा। अतः वृत्तिसमवायार्थः वर्णोनाम् उपदेशः, इष्ट अनुबन्धकरणार्थस्य वर्णानाम् उपदेशः, इष्टबुद्ध्यर्थस्य वर्णानाम् उपदेशः। यस्य उपदेशः न भवति तस्य असत्त्वसंज्ञा भवति, तन्न भवति। यथा अत्र हलवर्णानां कीदृशानां हलवर्णानाम् उपदेशः वर्तते, अर्धमात्रिक हलवर्णानाम् उपदेशः वर्तते। अत एव एकमात्रिक हलवर्णाः न भवन्ति, एकमात्रिकाः हलवर्णाः न भवन्ति। तादृशस्य हलवर्णस्य अनुपदिष्टत्वात्। तस्मात् यस्य उपदेशः भवति स एव अस्ति इति ज्ञायते। तस्मात् अत्र असत्त्वशङ्कायाः वारणाय अपि किं कृतम्? उपदेशः कृतः। तस्मात् वर्णानाम् उपदेशः किमर्थम् इति चेत् इदं सिद्धं वृत्तिसमवायार्थः वर्णानाम् उपदेशः, इष्टबुद्ध्यर्थस्य वर्णानाम् उपदेशः और अनुबन्धकरणार्थस्य वर्णानाम् उपदेशः, इष्टबुद्ध्यर्थस्य वर्णानाम् उपदेशः इति रीत्या वर्णानाम् उपदेशः आवश्यकः। अन्यथा व्याकरणतत्त्वस्य ज्ञानं न सम्भवति। वैयाकरणतत्त्वस्य वा सिद्धान्तस्य वा ज्ञानं न सम्भवति। पुनः अत्र जिज्ञासा भवति, भो अस्तु उपदेशः कृतः, उपदेशः करणीयः, किन्तु तत्र सम्यक्तया उपदेशः करणीयः, परनिष्ठितस्य उपदेशः करणीयः, साधुशब्दस्य उपदेशः करणीयः। असाधुरीत्या अपरिनिष्ठितस्य किमर्थम् उपदेशः कृतः? यतोहि किमस्ति? आ इ उ इत्यादि वर्णाः सन्ति। तत्र आ इ इत्यत्र किमस्ति? आद्गुण इत्यनेन गुण प्राप्तः, एवमेव अयादि आदेशः प्राप्तः। तत्र बहुसन्धि कार्यं प्राप्तं वर्तते। किमर्थं सन्धि कार्यं कृत्वा परिनिष्ठितं कृत्वा किमर्थं प्रयोगः न कृतः? किमर्थं सन्धिं कृत्वैव अपरिनिष्ठितैव किमर्थं प्रयोगः कृतः इति चेत् किमर्थम् उपदेशः कृतः इति जिज्ञासा भवति कि यहाँ पर क्यों आप बिना उसको क्या किए, संधि कार्य नहीं किए। और भी यहाँ क्या होना चाहिए? वर्णों से विभक्ति आना चाहिए, क्योंकि अर्थवान है सभी किसी न किसी अर्थ के बोधक हैं। लोके अर्थ विषयक बोधजनकत्वम अर्थवत्वम। तो अकारो वासुदेवः इकारो माया इति रीत्या किमस्ति? अर्थस्य बोधकाः अपि सन्ति एते वर्णाः इति रीत्या अर्थबोधकत्वात् लोके अर्थविषयकबोधजनकत्वात् किम् अतएव अस्य पत्यम् हि भवति। अस्य पत्यम् अशब्दात् किं भवति? अपत्ये अर्थे इह प्रत्ययः भवति, इह भवति। तस्मात् अकारः किमस्ति? अर्थवान् अपि वर्तते। इकारः सर्वे वर्णाः न वर्णेनाप्यनर्थकेन भवितव्यम् इति भाष्यकारेण उक्तं। न वर्णेनाप्यनर्थकेन भवितव्यम्। किं पुनर्सूत्रम्? तो वर्ण भी यहाँ का अनर्थक नहीं है, इसलिए लोके अर्थ विषयक बोधजनकत्वं वर्तते। तस्मात् अर्थवत्वं वर्तते। अर्थवत्वस्य सत्वात् अत्र कथं प्रातिपदिकं भवति? प्रातिपदिकं भवति चेत् स्वादुत्पत्तिः कथं न भवति भो? संधि प्राप्ता संधि कथं न भवति भो? स्वादुत्पत्तिः कथं न भवति? एवमेव वर्णात्कारः इति एकं वार्तिकं वर्तते, तेन अत्र कार प्रत्ययः कथं न भवति? तस्य अर्थः वर्तते वर्णबोधकात् कार प्रत्ययः। तर्हि अत्र वर्णबोधकं पदं किमस्ति? वर्णबोधकमस्ति आ इति, वर्णबोधकमस्ति इ इति। तस्मात् वर्णबोधक यथा ककारः अकारः इकारः उकारः इत्यादयः प्रयोगाः तु भवन्त्येव।
तस्मात् वर्णबोधकात् वर्णात् अकारात् आशब्दात् ईशब्दात् कार प्रत्ययः किमर्थं न प्रयुक्तः इति इत्यादयः जिज्ञासाः भवन्ति। तर्हि एतेषां जिज्ञासानां निवृत्तिः करणीया। सन्देहस्य निवृत्तिः व्याख्यानेनैव करणीयम्। अतएव श्रीमता नागेशेन उक्तं व्याख्यानतो विशेष प्रकृतिर्न हि सन्देहादलक्षणम्। सन्देहस्य निवृत्तिः व्याख्यानतः करणीया। तस्मात् तत्र व्याख्यानं करणीयम्। येन अत्र किं स्यात्, एतेषां सन्देहानां निवृत्तिः स्यात्। तर्हि कः कः प्रश्नः अत्र सञ्जातः वर्तते। प्रथमं तु सन्धि आ इ इत्यत्र गुणप्राप्तः कथं न भवति। ये इत्यादि अयादेशादि सन्धिः प्राप्तः स कथं न भवति। अपि च स्वादुत्पत्तिः प्राप्त अह इह इत्यादि प्रयोगः करणीयः। स्वादुत्पत्तिः कथं न कृतम् अर्थबोधकत्वात्। अपि च कार प्रत्ययः प्राप्तः तत् कथं न कृतं। कार प्रत्ययः कथं न कृतः, किमर्थं न कृतः इति अत्र जिज्ञासा भवति। तर्हि एतेषां जिज्ञासा एतेषां निवृत्तिः करणीया, व्याख्यानतः करणीया। तर्हि अत्र किं वर्तते, स्वादुत्पत्तिः कथं न भवति अथवा सन्धिः कथं न भवति। एतेषां निवारणं श्वः भविष्यति। एतेषाम् उपरि विचारः श्वः भविष्यति। अद्य समयः सञ्जातः वर्तते, तत्र श्वः इतोपि भविष्यति। पुनः एते प्रश्नाः अवश्यमेव स्मरणीयाः। श्वः पुनः एतेषाम् उपरि विचारः भविष्यति। एते अत्र कथं न भवन्ति, एतेषां प्राप्तिः वर्तते किन्तु कथं न भवति इत्यस्य उपरि विचारः श्वः भविष्यति। अद्य एतावदेव उक्त्वा अहं विरमामि। भवताम् अल्पारम्भः क्षेमकरः इति रीत्या भवतां समेषां स्वागतं। ये अत्र समुपस्थिताः सन्ति, ये अनन्तरं पश्यन्ति, तेषां समेषां स्वागतं व्याहरामि पुनः पुनः। अतः पुनः अहं पुनः श्वः मिलामः। अस्तु, हरि ओं, नमो नमः।